विश्व अन्नञ्च वीर्यं श्वसितं मातरिश्वा गतिर्वयः कर्म गुणप्रवाहः ईशस्य केशविदुः अम्बुवाहान् वासस्तु सन्ध्ये कुरुवर्य भूम्नः अव्यक्तमाहुर्हृदयं मनस्तु सचन्द्रमाः सर्वविकारकोशः विज्ञानशक्तिं मतिमामनन्ति सर्वात्मनः अन्तःकरणं गिरित्रः अश्वाश्वतर्युष्ट्रगजानखानि सर्वे मृगाः पशवः शोणिदेशे वचांसि तद्व्याहरणं विचित्रं मनुर्मनीषा मनुजो निवासः गन्धर्वविद्याधर चारणप्सरः स्वरस्मृतिर्ह्यसुरानीकवीर्यः एतद् वक्तव्यं किल त्रिविक्रम त्रयस्त्रिंशः श्लोकः नद्योश्च नाद्योऽथ तनूरुकानि अभूत् किल सः अभूत् वा तदपि अभूत् एतदुक्तं सर्वविकारकोशः एतत् सर्वम् उक्तं किल सर्वविकारकोशः आं स्मरामि तदनन्तरम् अपि अभूत् 35 अभूत् 36 वचांसि तद्व्याहरणं विचित्रम् अस्तु अश्वतरी इति उक्तम् अश्वतरी इति अर्थः अश्वतरी इत्यस्य गर्दभः वर्तते किल गर्दभ मीन्स् डोंकी गर्दभात् वडवायाम् उत्पन्ना अश्वतरी इति उच्यते अनन्तरं शोणिदेशे श्रिताः तस्मात् जाताश्च अनन्तरं वचांसि इति वर्तते वचांसि तद्व्याहरणं वचांसि इत्यस्य लौकिकवैदिकरूपाणि लौकिकवैदिकरूपाणि व्याहरणं तद्व्याहरणं तस्य हरेः शब्द उच्चारण रूप क्रिया इत्यर्थः व्याहरणं नाम उच्चारण रूप क्रिया भगवतः शब्दोच्चारण रूप क्रिया किम् इति चेत् वचांसि वचांसि इत्यस्य लौकिक वैदिक रूपाणि सर्वाण्यपि रूपाणि तद्व्याहरणं तस्य हरेः शब्दोच्चारण रूप क्रिया आचार्य अस्मत् ग्रन्थे अस्मत् पाठ्ये वयांसि तत् व्याकरणं विचित्रम् वयांसि इत्युक्ते पक्षिणः तत् व्याकरणं विचित्रम् किञ्चित् भिन्नं व्यत्यासः वर्तते वचांसि तद्व्याहरणं विचित्रम् इति वर्तते अत्रापि विचित्रं नाम अनेकरूपम् इत्यर्थः तद्व्याहरणं नाम हरेः शब्दोच्चारणरूपक्रिया परन्तु वयांसि इति तत् कथं वक्तुं शक्यते वयांसि नाम पक्षिणः इत्यर्थः पक्षिणः व्याकरणं तत् व्याकरणं वयांसि तत् वचांसि वचांसि नाम व्याकरणादि तत् समीचीनं भवति वचांसि लौकिकवैदिकानि विचित्रं तस्य व्याहरणं शब्दोच्चारण आश्रितानि अथवा भगवतः शब्दोच्चारण रूप क्रिया या क्रिया वर्तते तज्जातानि वचांसि इत्यर्थः तत्र समीचीनं भवति अत्र कः अर्थः शिलप्रभुपादः लिखति स्वानुवादे इत्युक्ते भिन्न पक्षिणः ते भगवतः विचित्र अभिरुचि अनुरूपं वर्तते प्रतिमा भगवतः अनुरुचेः प्रतिमा परन्तु तद् व्याहरणम् इत्यस्य किं करणीयम् व्याहरणं नाम
व्याकरणं तत्र शब्दाः एव अर्थः नैव तत् व्याहरणं नाम तत् भगवतः तस्य भगवतः व्याहरणं व्याहरणं नाम उच्चारणरूपक्रिया उच्चारणम् एवञ्च भगवतः उच्चारणं किं भवति वचांसि भवति वचांसि भवितुम् अर्हन्ति किल वयांसि इति उक्ते पक्षिणः भगवतः शब्दरूपक्रिया वयांसि इति कथं वक्तव्यम् इति चिन्ता भवति अयम् एकः आम् वस्तुतः किञ्चित् न सङ्गच्छते प्रतीयते परन्तु अत्र आङ्ग्लभाषायां कथं श्रूयते इदानीं किञ्चित् पठामि अनुवादं एकनिमेषं तत्र धावितवान् varieties of birds are indications of his masterful artistic sense. Yes. What in the starting? Varieties of birds are indications of his masterful artistic sense. Yes. So वयांसि विचित्रम् इति तत्र लेखनीयं भवति अर्थात् वयांसि नाम पक्षिणः तेषां विचित्रं नाम नादविशेषः इति भवेत् नादविशेषः भगवतः उच्चारणम् इति वक्तुं शक्यते तद्वक्तुं शक्यते परन्तु तत्र वचांसि इति कष्टं भवति पक्षिणां विचित्रं नादः इति यदि भवति तर्हि षष्ठीविभक्तेः आवश्यकता भवति वयांसि इत्युक्ते पक्षिणः इत्यर्थः पक्षिणः तद्व्याहरणं क्रिया उच्चारणम् इति भवेत् भवतु अस्माकं तथापि वक्तुं यदि शक्यते तर्हि अस्माकं वैभवम् इत्येव वयं जानीमः तत्र दोषः कः कोऽपि दोषः एवं तथा यदि भवति तदपि समीचीनं भवति एवं यदि भवति एतदपि समीचीनं भवति चेत् तर्हि अस्माकं संस्कृतस्य वैभवम् इत्येव वयं जानीमः परन्तु पूर्वं ई प्राणिनः पक्षिणः इति सर्वेषां यदि एकदेव ग्रहणं भवति तर्हि वयम् इति कथनं न सङ्गच्छते यदि एकवारं तथा भवति चेत् पुनः तद् वक्तव्यम् इति नास्ति अग्रे मनीषा स्मृति इत्यादि तत् आम् यदि वयांसि भवति चेत् तर्हि तद् समूह अननुरूपं भवति न सङ्गच्छते समूहानुरूपम् एवं वा व्याहरणं मनुः मनीषा मनुजो निवासः इति वर्तते मनुः नाम स्वायम्भुव मनुः स्वायम्भुव मनुः मनीषा विचाररूपा बुद्धिः भगवतः विचाररूपा या बुद्धिः वर्तते सा बुद्धिः मनुः इति उच्यते मनीषा इति उच्यते अर्थात्
तस्मात् बुद्धेः सकाशात् अयं स्वायम्भुव मनुः समुत्पन्नः इत्यर्थः अस्माभिः स्वीकरणीयम्। तथा तथा अन्वयः भवितुम् अर्हति। तस्य मनीषा बुद्धिः यतः श्रुतौ एवं वर्तते, ते वायवे मनवे बाधिताय इति श्रुतिः। ते वायवे मनवे बाधिताय इति श्रुतिः वर्तते। अतः मनवे इत्यस्य बाधिताय वायवे इति श्रुतिः। एवञ्च मनुः स्वायम्भुवो वा अथवा अत्र श्रुतौ पुनः वायवे मनवे इति उक्तम्। एवञ्च मनुः नाम वायुः इत्यर्थः भवति। ये श्रुतौ एवम् उक्तं किल, ते वायवे मनवे बाधिताय इति वर्तते। अतः वायवे मनवे इति उक्तम्। अतः वायुः मनुशब्दार्थः। सः वायुः कस्मात् समुत्पन्नः इति चेत् बुद्धेः सकाशात् समुत्पन्नः इति एकः अर्थः। अथवा मनुः नाम स्वायम्भुव मनुः। स्वायम्भुव मनुः मनीषा नाम किं? मनीषा नाम विचारः इति। भगवतः विचारात् समुत्पन्नः अयं स्वायम्भुव मनुः इति वक्तुमपि अत्र शक्यते। विचारशक्ति जातत्वात् मनोः स्मृतिकर्तृत्वं वर्तते। स्मरणस्य कर्ता अस्माकं स्मृतिजनकः कः? मनुः। अतः स्मृतिकर्तृत्वं मनोः तत्सङ्गच्छते। अनन्तरं वचांसि तद्व्याहरणं विचित्रं मनुर्मनीषा मनुजः इति वर्तते। मनुजः नाम मनुष्यः। निवासः इत्यस्य अर्थः किं? निवसनकर्मजनितत्वात्। निवसनकर्म, निवासः, तदीय निवासनक्रिया। स्वायम्भुव मनुः। मनोः सकाशात् जातः कः? प्रियव्रतः एवं उत्तानपादश्च। एवञ्च प्रियव्रतादिः मनुजः इति उच्यते। एवञ्च प्रियव्रतादिः निवासः, तदीय निवासनक्रिया इत्यर्थः। गन्धर्वादीनाम् उत्पादिका स्मरस्मृति यस्य सः उत्तरत्र गन्धर्व विद्याधर चारण अप्सरः इति तत्र वर्तते। इन्नु पुनः गन्धर्वादीनाम् उत्पादके स्वरस्मृति, गन्धर्वादीनाम् उत्पादकम् उत्पादके भवति। उत्पादिका उत्पादिके स्वरस्मृति यस्य सः गन्धर्व विद्याधरण चारण अप्सर स्वरस्मृति असुरानीक वीर्यः इति उक्तम्। ज्ञातं वा? गन्धर्वादीनाम् उत्पादिके भवति स्वरस्मृति, स्वर भगवतः स्मृतिश्च। स्वरस्मृति स्वरस्मृतिः इति भवति। कथं स्वरस्मृतिः इति रूपं कथम् इच्छेत्? स्वरस्मृति यस्य सः स्वरस्मृतिः। गन्धर्व विद्याधर चारण अप्सरः स्वरस्मृति स्मृतिः इति तत्र एकमेव पदं तत्। ज्ञातं वा त्रिविक्रमः? एकं पदं तत्र। गन्धर्व विद्यास्मृतिः इति एकमेव पदम् इति ज्ञातव्यम्।
स्वरः नाम किं? स्वरः नाम षड्जात्मः। स्मृतिः स्मृतिः नाम अतीतविषयज्ञानम्। अतीतविषयज्ञानं स्मृतिः। संस्कारजन्यं ज्ञानं स्मृतिः इति उच्यते किल। एवञ्च अतीतविषयज्ञानं स्मृतिः। अतीतविषयं नाम अनुभवाति अतीतस्य अनुभवस्य अनुभवविषयक किञ्चित् व्यत्यासः भवति आचार्य। न श्रूयते। गंधर्व विद्याधर चारण भिन्नौ एव एते पदे गंधर्वादीनां द्वन्द्वैकभावः। एवञ्च गंधर्वाश्च विद्याधराश्च चारणाश्च अप्सराः अप्सरसश्च इति एवं करणीयम्। एवं एकवद्भावः। एवञ्च द्वन्द्वसमासः द्वन्द्वसमासे एकवद्भावः आगच्छति। अतः गन्धर्वविद्याधर चारण अप्सरः इति एकवचनम् आगच्छति। एवञ्च गन्धर्वादयः स्वरस्मृतिः तदीय षड्जादि स्मरस्मरणम् इत्यर्थः। अनन्तरं स्मृतिः असुरानीकवीर्यः इति वर्तते। एकमेव पदम् असुरानीकम् अर्थात् असुरसमूहवीर्यम्। असुरसमूहः वीर्यं नाम पराक्रमः। यस्य तदाश्रितः सामानाधिकरण्यं युज्यते। असुरानीकवीर्यः इति उक्तम्। असुरानीकवीर्यः इति एकं पदं भवति। तदानीम् असुरानीकं नाम किम्? असुरसमूहः इत्यर्थः। असुरानीकं वीर्यं यस्य सः असुरानीकवीर्यः। ज्ञातं वा? अनीकं नाम समूहः। अनीकम् इत्यस्य अर्थः कः? अनीकं नाम समूहः इत्यर्थः। सैन्यं सैन्यम्। अनीकं नाम सैन्यं, समूहः। अनन्तरं वचांसि तद्व्याहरणं विचित्रं मनुर्मनीषा मनुजो निवासः त्वया किमुक्तं पूर्वं त्रिविक्रम। अत्र वयांसि इति न भवेत्, वचांसि इत्येव स्यात्। कुतः इति चेत् उत्तरत्र पुनः मनीषा इति वर्तते। बुद्धिः इति मनीषा नाम बुद्धिः इति। एवञ्च बुद्धेः तद्व्याहरणक्रिया तयोर्मध्ये तयोः पूर्वापरीभावः सङ्गच्छते इति त्वया उक्तम्। उत्तरत्र मनीषा इति उक्तम्, अत्र तद्व्याहरणम् इति उक्तं। तद्व्याहरणं किं भवति? वचांसि एव भवति इति। परन्तु एवं वर्तते सर्वत्रापि, पक्षिणां कीटानां सर्वेषां प्राणिनां पक्षिणां च योऽयं स्वरः वर्तते, सः स्वरः कीदृशः? सः ते शब्दं कुर्वन्ति किल। किं कुर्वन्ति? भगवतः अद्भुतत्वं वीक्ष्य ते एवं व्याहरन्ति इति छान्दोग्य उपनिषदेषु एवम् उक्तं वर्तते। गोमेदिका इति वर्तते किल। किम् अन्यान्यप्राणिनः वर्तन्ते। इदानीं सिंहः भवेत्, व्याघ्रः भवेत्,
तयोः गर्जनं भवति। गर्जनं किं नाम? एवञ्च तादृशशब्द ध्वनिरपि भगवन्तं स्तौति इति उच्यते। प्राणिनां पक्षिणां मेघानां गर्जनमपि भगवन्तं स्तौति इति उच्यते। लौकिक वैदिक वेद भिन्न वर्णात्मक ध्वन्यात्मक अशेष शब्दार्थ इति उच्यते। ध्वन्यात्मक शब्दानामपि भगवद्वाचित्वं वर्तन्ते। भगवद्वाचित्वं भगवद्वाचित्वमेव वर्तते तेषां शब्दानामपि। अतः किं वदन्ति? भगवतः अद्भुतसामर्थ्यम्। अतः तादृशध्वनेः तादृशः अर्थः वर्तते। लेपर्ड उच्यते किल? लेपर्ड वदति इति शास्त्रेषु उच्यते। ब्रह्माननः क्षत्रभुजो महात्मा विडुङ्गृश्रित कृष्णवर्णः स्वाहा स्वदा वीर्यगुणोपपन्नः अमोघः इति वर्तते। ब्रह्माननः क्षत्रभुजः इति वर्तते। ब्रह्म इत्यस्य ब्राह्मणजात्यभिमानी ब्रह्म आननम् इति उक्तम्। आननं ब्राह्मणजात्यभिमानी वर्तते। कः? ब्रह्मा। एवञ्च ब्रह्माननः इत्यस्य अर्थः कः? ब्राह्मणजात्यभिमानी योऽयं ब्रह्मा वर्तते सः ब्रह्मा आननं यस्य आननं सः ब्रह्माननः कः? भगवान् विष्णुः इत्यर्थः। अर्थात् भगवतः आननं ब्राह्मणजात्यभिमानिनः जनकम् इत्यर्थः। ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यकृतः ऊरू तदस्य यद्वैश्यः पद्भ्यां शूद्रो आजायत इति उक्तम्। एवञ्च ब्राह्मणस्य मुख जातत्वं नाम किम् इत्यस्य ब्राह्मणजात्यभिमानिनः चतुर्मुखब्रह्मणः भगवत्सकाशात् उत्पत्तिः इति। ब्राह्मणोऽस्य मुखमासीत् इत्यस्य अर्थः कः? ब्राह्मणः अर्थात् ब्राह्मणजात्यभिमानी भवति चतुर्मुख ब्रह्मा तस्य जनकः अयं भगवान् इत्यर्थः। एवम् अग्रेपि अस्माभिः ज्ञातव्यं भवति। एवं क्षत्रं क्षत्रियजात्यभिमानी अन्यः वर्तते। सः भुजः भगवतः भुजः भवति यस्य सः इत्यर्थः। क्षत्रभुजः इति अतः अत्र एवम् उच्यते। एवञ्च अत्र किं वर्तते? अत्र इदानीं क्षत्रभुजः इत्येव वर्तते। क्षत्रजातेः उत्पादकौ भुजौ यस्य सः क्षत्रभुजः। क्षत्रियजातेः उत्पादकौ भवति भगवतः भुजौ। अतः क्षत्रियजातेः उत्पादकौ भुजौ यस्य सः क्षत्रभुजः इत्यर्थः। अनन्तरं विशां जनकौ ऊरू। ऊरु इति द्विवचनं भवति। ऊरु ऊरुणि ऊरूणि इति वर्तते। अतः ऊरु इत्यस्य तत्र ऊरु विशां जनकौ ऊरु ऊरु
ऊरु ऊरुः ऊरू ऊरवः इति पुल्लिङ्गे अपि वर्तते। ऊरुः ऊरू ऊरवः। ऊरुः ऊरुः नाम थैस्। ऊरुः ऊरू ऊरवः। ऊरू इत्यस्य किम् एवञ्च विशाम् ऊरू जनकौ ऊरू यस्य सः विडूरुः विट् ऊरुः इति रूपं भवति। तथा क्षत्रां क्षत्रस्य ಅಂತ ಇಟ್ಕೋಬೇಕಲ್ಲಿ ತತ್ರ ಕ್ಷತ್ರस्य ಭುಜೌ ಯಸ್ಯ ಸಹ ಕ್ಷತ್ರಭುಜಃ इति वक्तव्यम्। विट् अनन्तरं पुनः अङ्घ्रिश्रितकृष्णवर्णः इति वर्तते। अङ्घ्रिश्रितः कृष्णवर्णः कृष्णवर्णः इत्यस्य अर्थः कृष्णवर्णः शूद्रजाति। एवञ्च वर्णो नाम जातिविशेष वर्ण जाति। कृष्णवर्णः नाम शूद्रजातिः इत्यर्थः। एवञ्च कृष्णवर्णः अङ्घ्रिश्रितः भगवतः पादं श्रितः कृष्णवर्णः शूद्रजातिः यस्य सः अङ्घ्रिश्रित कृष्णवर्णः इति रूपं भवति। अनन्तरं स्वाहा स्वदा वीर्यगुणोपपन्नः इति वर्तते। देवपितृभ्यः विनियुज्यमानम् अन्नम् अस्माभिः दीयमानं देवेभ्यः दीयमानम् अन्नं स्वाहा इति उच्यते। पितृभ्यः दीयमानं हविः अन्नं स्वधा इति उच्यते। अतः स्वाहा स्वधा वीर्यगुणोपपन्नः इति वर्तते। अर्थात् देवपितृभ्यः विनियुज्यमानं यदन्नं वर्तते तत् स्वाहा स्वधा इति उच्यते। एवञ्च स्वाहा च स्वधा च स्वाहा स्वधे तयोः उत्पादकः वीर्यगुणः तादृशवीर्यगुणेन उपपन्नः युक्तः कः भगवान् हरिः। अतः स्वाहा स्वधा वीर्यगुणोपपन्नः इत्युक्तम्। हव्यात्मकः इत्यस्य अर्थः कः? हव्यं हव्यस्य तदेव उच्यते। देवान् उद्दिश्य दीयमानं द्रव्यं हव्यम् इति उच्यते। हव्यस्य जनकः आत्मा मध्यदेहः यस्य सः हव्यात्मकः इत्यर्थः। अत्र हव्य आत्मकः इति वर्तते। आत्मकः इत्यस्य आत्मा इत्यस्य अत्र मध्यदेहः इत्यर्थः। अतः हव्यस्य जनकः भगवतः मध्यदेहः वर्तते। अतः हव्यस्य आत्मा यस्य सः हव्यात्मकः इति रूपम्। कर्मवितानयोगः इति वर्तते। कर्मवितानयोगः नाम अग्निष्टोमादि कर्मवितानस्य अर्थात् अग्निष्टोमादि कर्मवितानस्य समूहस्य उत्पादकः योगः। योगः नाम उपायः। भगवान् एव अग्निष्टोमादि होमादीनाम् उत्पादने उपायो भवति। अतः अग्निष्टोमादि होमस्य कर्मवितानस्य उत्पादकः उपायः वर्तते यस्य सः कर्मवितानयोगः हरिः। वितानं नाम किम्? कर्मवितानं नाम कर्मविस्तारः समूहः इत्यर्थः। अग्निष्टोमादि कर्मवितानस्य कर्मविस्तारस्य उत्पादकः कः इति चेत् उत्पादकः उपायः भगवतः उपायः।
भगवतः उपायः। अतः उपायः यस्य सः भगवान् एव हरिः। ब्रह्माण्डनक्षत्रभुजो महात्मा विडूरङ्घ्रिश्रितकृष्णवर्णः स्वाहा स्वदा वीर्यगुणोपपन्नः अव्यात्मकः कर्मवितानयोगः। इयानसौ ईश्वरविग्रहस्य यः सन्निवेशः कथितो मया ते संधार्यते अस्मिन् वपुषि स्थविष्टे मनस्त्वबुद्ध्या न यतोऽस्ति किञ्चित् न यतोऽस्ति किञ्चित्। अनन्तरं शुकाचार्यः परीक्षित् उद्दिश्य वदति इयान् असौ ईश्वरविग्रहस्य वैराजः इति यः पुरुषः उक्तः सः पुरुषः ईश्वरः एव। एवञ्च वैराजाख्यस्य पुरुषस्य हरेः हरिः वर्तते, तस्य विग्रहस्य देहस्य यः सन्निवेशः वर्तते, यः सन्निवेशो नाम यः अवस्थितिः, या अवस्थितिः वर्तते, अवस्थितिविशेषः सन्निवेशः इत्युच्यते। तत्तत् स्थाने तेषां तत्र तत्र स्थितिः, एवञ्च अवस्थितिविशेषः एव सन्निवेशः इति उच्यते। विशेषः सः इयान् वर्तते, इत्थं भूतः वर्तते, एवं भूतः वर्तते मया उक्तम् इति। एवञ्च भगवतः बुद्धिः नाम कः, भगवतः चक्षुः नाम किम्, अनन्तरं नासिका नाम का, ग्रीवा नाम का, एतत् सर्वं भगवद्देहे ये अवयवाः सन्ति, भगवति च याश्च क्रियाः उत्पद्यन्ते, याश्च क्रियाः सन्ति, तत्सर्वं संकलय्य अत्र उक्त्वा तस्य रूपाणि कानि इत्यपि अत्र उक्तम्। एवञ्च यतः इयानसौ ईश्वरविग्रहस्य यः सन्निवेशो कथिता मया ते, यः सन्निवेशः सः मया त्वदर्थं मया कथितः, मया सम्यगेव एतावत्पर्यन्तं प्रतिपादितः। अनन्तरं संधार्यते अस्मिन् वपुषि स्थविष्टे, एवञ्च स्थविष्टं नाम उत्तमम् इत्यर्थः। अस्मिन् स्थविष्टे अत्यन्तम् उत्तमे अस्मिन् भगवतः देहे स्थविष्टे अस्मिन् वपुषि मनः स्वबुद्ध्या संधार्यते इति। योगिभिः मनः अस्मिन् स्थविष्टे सर्वोत्तमे वपुषि स्वबुद्ध्या संधार्यते, स्वबुद्ध्या स्वमनः तत्र निक्षिप्यते। कुत्र निक्षिप्यते? भगवति निक्षिप्यते। कीदृशे भगवती इति चेत् पूर्वोक्तरूपे भगवती अर्थात् अंडकोशः यः वर्तते सः अंडकोशः पूर्णरूपेण भगवतः प्रतिमा इति प्रतिमा एव भवति। एवञ्च प्रतिमायां भगवतः अवयवाः के इति उक्तं। तत्र अवयवाश्रितानि आश्रिताश्च लोकाः के, प्राणिनः पक्षिणः, एतत् सर्वमपि पूर्णरूपेण उक्तम्। एवञ्च सर्वं केषां ज्ञातं चेत् योगिनाम् एतत् सर्वं ज्ञातम्। अतः ते किं कुर्वन्ति? यदा ध्यानमग्नाः भवन्ति, चक्षुषी निमील्य यदा ध्यानमग्नाः भवन्ति, तदानीम् अंडकोशं स्मृत्वा अयम् अंडकोशः भगवतः प्रतिमा इति भावनां विधाय तस्यां प्रतिमायां ये अवयवाः सन्ति तेभ्यः केषाम् उत्पत्तिः इत्यादिकं सर्वं ध्यानसमये विचारयन्ति। तदेव ध्यानमित्युच्यते। इदानीम् उच्यते
खण्डः मुच्यते इत्यस्य एवं Чари иданим на шруяте кимапи. А, вы тут. Я думал, вы куда-то ушли. Я просто так лежу. Нет. А, я понял. Да. Что-то пропало. Чари мне в WhatsApp написал 4 точки и запятую. Я не знаю, что это значит. Ачарья, ким бхавана трасти. Хариом. Так, смотри. Хариом. Что-то вообще связь плохая была. Хариом, хариом. А даже вот WhatsApp, похоже, у него не идет. А, нет. Хариом. पद्मावती पद्मावती अहं वदामि इदानीं श्रूयते वा А, श्रूयते, किन्तु М. Так что, вы согласны с их падхой?